श्रीमत् कालिकाष्टकम् कालिकाष्टकं गलद्रब्दमुण्डाबलीकण्ठमाला महाघोरुरावा सुदंष्ट्राकराला विवस्त्रा स्वसाना लयामुक्तकेशी महाकालकामा तुलाकालिकेयम् जेवामयुक्मे शिरोसिं दधाना वरं दसुयुक्मे भयं वै तथैव सुमद्यापितुङ्गस्तनाभारणम्रा दयासु स्मिता स्या सभद्दकर्णपतंसा लसत्प्रेतपानिं प्रयुक्तैककञ्ची का सवापारमञ्चादिरूढाशिवाविश्चतुर्दीक्सु विरञ्चादिदेवा स्त्रयस्ते गुणास्त्रीं समाराध्यकालीं प्रदाना बभूव अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवा जगन्मोहनीयं तु बाब्बादिनीयं सुहिपोषिनीशत्रुसंहारनीसं वचस्तं वनीयं किमुच्चाटनीयम् स्वरूपं त्वदीयं न विन्दन्ति देवा इयं सर्वदात्रि पुनः कल्पवल्लि मनोजास्तु कामन् यतर्थं प्रकुर्यात् तथा ते कृतार्ता भवन्नीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवा सुरापा नमक्ता नुरक्ता लसत्पूतचित्ते सदवीवर्ते जपध्यानपूजा सुदादौतपङ्का स्वरूपं तदीयं न विन्दन्ति देवा चिदानन्दकन्दं हसन्मन्दमन्दम् शरच्चन्द्रकोटी प्रवापुञ्जबिम्बं मुनीनं कवीनं प्रति दोपयन्तम् स्वरूपं तदीयं न विन्दन्ति देवा महामे सुरक्तापि सुरत्तापि सुभ्रा कदाचित् विचित्रा प्रतिनियोगमाया न बाला न विद्धा न कामातुरापि स्वरूपं तदीयं न विन्दन्ति देवा स्वमस्सापराधं महावोक्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतन् चापल्यभावत् स्वरूपं तदीयम् विन्दन्तिदेवा यदि ध्यानयुक्तं पठेत्यो तदं सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धि मृते चापि मुक्ति स्वरूपं तदीयं न विन्दन्ति देवा स्वरूपं तदीयं न देवा, स्वरूपं तदीयं न देवा इति श्रीमश्शङ्कराचार्यविरचितं श्रीकालिकाष्टकं सम्पूर्णम्